वंदे प्रसन्न प्रसन्नबलना सौभाग्यदा भाग्यदा हस्ताभ्या अभय प्रदान मणिगण विधेभूषिता भक्ता फल प्रदान हरिब्रह्दि सेवाश् पंकज शख पद्मुता सदा शक्ति भी सरसी जल सरोजहस्ते धवनतमाशुकगंधमाशोभे भगवती हरिवल्लभे े त्रिभुवनभूतिकरि प्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिका चं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मी नित्यपुष्टां विभावयीम् अदितिं च दितिं वसुधां वसुधारिणीं नमामि कमल क्रोर अनुग्रह परां बुद्धि अनघा हरिवल्लभा अशोका अमृतां दीप्तां लोकशोक विनाशिनी नमामि धर्मन करुणां लोकमातरम् पद्म प्रिया पद्म पद्माक्षी पद्म सुंदरी पद्मोद्भवा पद्म मुखी पद्मनाभ देवी पद्मिनी तुर्भुजां चन्द्ररूपाम् इन्दिरां इन्दुशीतलाम् पालाजननीं पुष्टिं शिवाम् शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणं शान्तां शुक्रमाल्यां वरां श्रियम् भास्करीं बिल्लनिलयां वरारोहां यजस्विनी वसुन्धरामुदाराङ्गाम् अरिणीं हेममारिणी धन धान्यकरीं सिद्धिं स्त्रैरसौम्याशुव प्रदाम् नृपवेश्म गतान्दा वरलक्ष्मीं वसुप्रदाम् शुभाराम् हिरण्यप्राकारां समुद्रतनयाम् जयाम् नमामि मङ्गलां देवी विष्णुवक्षस्थलस्थितां विष्णुपत्नी